अथा श्री शनि वज्र पंजर कवचम विनियोगः। अस्य श्री शनेश्चर कवच श्रोत्र मंत्रस्य कश्यप ऋषि अनुष्टुप छंदः शनेश्चरो देवता श्रीं शक्तिः शूं कीलकं शनेश्चर प्रत्यर्थे पाठे विनियोगः। नीलांबरो नीलवपु किरीटी गृध्रस्थित त्रासकरो धनुष्मान चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यादरदः प्रशान्तः। ब्रह्मा उवाच शणूधवमृषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनेश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनेश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मज्ञः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वा सितस्थता नाभिं गृहपतिं पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्गपातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्य निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् शयते प्रभु। इति श्री ब्रह्मांड पुराणे ब्रह्म नारद संवादे शनि वज्र पंजर कवचम संपूर्णम्। ओम नीलांबरो नीलवपु किरीटी गृध्रस्थित त्रासकरो धनुष्मान चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यादरदः प्रशान्तः। ब्रह्मा उवाच शणूधवमृषयः सर्वे शनिपीडाहरं महत कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनेश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनेश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मज्ञः पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वा
सितस्थता। नाभिं गृहपतिं पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्यय जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्य निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वानशयते प्रभु। इति श्री ब्रह्मांड पुराणे ब्रह्म नारद संवादे शनि वज्र पंजर कवचम संपूर्णम्। नीलांबरो नीलवपु किरीटी गृध्रस्थित त्रासकरो धनुष्मान चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्यादरदः प्रशान्तः। ब्रह्मा उवाच शणूधवमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनेश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनेश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रे छायात्मज्ञः पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वा सितस्थता। नाभिं गृहपतिं पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्यय जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौर्य निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वानशयते प्रभु। इति श्री ब्रह्मांड पुराणे ब्रह्म नारद संवादे शनि वज्र पंजर कवचम संपूर्णम्।